कटाक्षशतकम् 11-20 यान्ति सदैव मरुदाम् अनुकूलभावम् ब्रूवल्लिशक्रधनुः उल्लसितारसार्द्राम् कामाक्षि कौतुकतरङ्गित नीलकण्ठा कादम्बिनीव तव भाति कटाक्षमाला गङ्गाम्भसि स्मितमये तपनात्मजेव गङ्गाधरोरसि नवोत्पलमालिकेव वक्त्रप्रभासरसि शैवलमण्डलीव कामाक्षि राजति कटाक्ष रुचिच्छठाति संस्कारतः किमपि कन्दलितान् रसज्ञ केदारसीम्नि सुधियाम् उपयोगयोग्यान् कल्याणसूक्तिलहरी कलमाङ्कुरान्नः कामाक्षि पक्ष्मलयतु त्वदपाङ्गमेघः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मालिन्यभूः श्रुतिपथाक्रम जागरूगः कैवल्यमेव किमु कल्पयते नतानां कामाक्षि चित्रमपि ते करुणाकटाक्षः सञ्जीवने जननि सूतशिलीमुखस्य सम्मोहने शशिकिशोरकशेखरस्य संस्तम्भने च ममताग्रहचेष्टितस्य कामाक्षि वीक्षणकला परमौषधं ते नीलोऽपि रागमधिकं जनयन् पुरारेः लोलोऽपि भक्तिमधिकां दृढयन्नराणां वक्रोऽपि देवि नमतां समतां वितन्वन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः कामद्रुहो हृदययन्त्रणजागरूका कामाक्षि चञ्चलदृगञ्चल मेखलाते आश्चर्यमम्ब भजतां झटिति स्वकीयं सम्पर्क एव विधुनोति समस्तबन्धान् कुण्ठीकरोतु विपथं मम कुञ्चितभ्रू चापाञ्चितश्रितविदेग भवानुरागः रक्षोपकारमनिशं जनयन् जगत्यां कामाक्षि रामयिव ते करुणाकटाक्षः श्रीकामकोटिशिवलोचनशोषितस्य शृङ्गारबीजविभवस्य पुनः प्ररोहे प्रेमाम्बसार्द्रमचिरात् प्रचुरेण शङ्के केदारमम्ब तव केवलदृष्टिपातम् माहात्म्यक्षेवधि रसौ तव दुर्विलङ्घ्य संसारविन्द्य गिरिकुण्ठनकेलिचुञ्चुः धैर्याम्बुधिं पशुपतेः चुलुकीकरोति कामाक्षि वीक्षण विजृम्भन कुम्भजन्मा